ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्ययाथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते भावकर्मतिङ्प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चमे पाठे वयं तत्र सर्वादौ तावत् तपोनुतापे च इत्यत्र यदुदाहरणं प्रदत्तं तत्र तपधातोः अकर्मकत्वात् भावे अपि उदाहरणं शक्यते इति तत्रोक्तं। यद्वा पापेन पुंसा कर्त्रा अशोचीत्यर्थः इति। नाम कर्मणि अपि लुङ् तत्र उदाहृतः, भावे अपि लुङ् तत्र उदाहृतः। ततः दीयते धीयते इत्यादिषु गुमास्थाकापाजाहातिसाङ्घदित्यनेन ईत्वं स्मारितं। ततश्च ग्लै हर्षक्षये इत्यत्र आदे च उपदेशेष्टि इत्यनेन तत्र ईत्वं तत्र आत्वन् न भवति इति युक्त्या प्रदर्शितं। तत्रोक्तम् आदेचः इत्यत्र अशितीति कर्मधारयात् इत्तसंज्ञकशकारादौ निषेधः। एषः आदिः एषः आदिशित्वाभावात् तस्मिन्नात्वम् अतः जग्ले इत्यादीनि रूपाणि भवन्ति इत्युक्तं। ततः दाधातोः धाधातोः ग्लै धातोः च लुडादिषु योगागमव्यवस्था अस्माभिः दृष्टा। तदर्थं सूत्रं पठितम् आतो युक्चिण् कृतोः इति। तत्र सूत्रस्य अर्थः दृष्टः। आदन्तानां योगागमः स्यात् चेणि ङीति णीति कृति च इति पठितं। ततः दायिता दाता दायी शीष्ट दासीष्ट अदायी अदायिषाताम् अधिषाताम् अधायिषाताम् अधिषाताम् अधिषाताम् अग्लायिषाताम् अग्लासाताम् इत्यादीनि रूपाणि साधितानि। ततः सिसिच सीयुटतासिषु इत्यादि सूत्रे अनादयः यधातवः पठिताः तान् आदाय अपि विशेषाः उक्ताः। तत्र हन्यते हन्धातोः कर्मणि प्रयोगः हन्यते इति पठितः। अचिण्णलोः इत्युक्तेर्हनस्थो न नाम हनस्थो चिण्णलो नाम हनः तकारादेशः न इत्युक्तं। हो हन्ते नुण्णेषु इत्यनेन कुत्रे सति घानिता हन्ता इत्यादीनि रूपाणि भवन्ति इत्युक्तं। लृटि घानिष्यते हनिष्यते। आशीर्लिङि तु वधादेशस्य अपवादश्चिण्वद्भावः आर्धधातुके सीयुडि विशेषविहितत्वात् घानि शीष्टा इति तत्र पठितं। पक्षे वधिशीष्ट इत्यपि भवति इत्युक्तं। ततः अघानिषाताम् अहसताम् इत्यादीनि रूपाणि पक्षे वधादेशश्चोक्तः। अवधि अवधिषाताम् अघानिष्यत अहनिष्यत इत्यादीनि रूपाणि तत्र साधितानि। ततः अग्रे उक्तं न च स्यादिषु चिण्वदित्यतिदेशाद् वधादेशः स्यादिति वाच्यम् अङ्गस्य इत्यधिकारात् अङ्गस्य एव अतिदेशात् इति सैद्धान्तिकः विषयः अत्र यः उक्तः सः अपि अस्माभिः विस्तरेण पठितः। तदनन्तरं सूत्रे गृहीतस्य ग्रह इति धातोः विषये अग्रे पठितं। गृह्यते इति रूपं तस्य कर्मणि साधितं। ततः तत्रोक्तं चिण्वदिटो न दीर्घत्वं प्रकृतस्य वलादिलक्षणस्य एव इटः ग्रहोलिदीर्घः इत्यनेन दीर्घविधानात्। अतः ग्राहिता गृहीता ग्राहिष्यते गृहीष्यते ग्राहिशीष्ट गृहीशीष्ट अग्राहि अग्राहिषाताम् अग्रहीषाताम् इत्यादीनि रूपाणि तत्र साधितानि। ततः दृश्यते नाम तत्र दृशधातुः अपि पठितः सीयुटतासिषु इत्यादि सूत्रे। तस्य दृश्यते अदर्शी अदर्शिषाताम् इत्यादीनि रूपाणि साधितानि। तत्रोक्तं सिचः कित्वात् अं न भवति
दृक्षाताम् इत्यादीनि रूपाणि तत्र दृष्टानि। ततः गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। सिचः कित्वादं नेति लिङ्सिचावात्मनेपदेषु इति सिचः कित्वात् सृजीदृशो झल्यमकिति इति अं न भवति अकिति इति पर्युदासादित्यर्थः। अथ गृधातोः कर्मलकारे यकि ऋत इत्वे हलिच इति दीर्घे गीर्यते जगरे इति लिटि। लुटितासि चिण्वत्वपक्षे गारिता चिण्वत्वाभावे वलादिलक्षणे इति गुणेरपरत्वे गरिता गरीता वृतो वा इति वा दीर्घः गारिष्यते गरिष्यते गरीष्यते गीर्यताम् अगीर्यता गीर्येत गारिशीष्ट। चिण्वत्वाभावपक्षे तु लिङ्सिचोरात्मनेपदेषु इडविकल्पः। इडभावपक्षे उश्च इति कित्वम् इत्त्वं प्रपरत्वं हरिच इति दीर्घः षत्वं गीर्षीष्ट इटपक्षे तु गरिशीष्ट इत्यादीनि रूपाणि तत्र साधितानि। क्षन्तव्य इति एतावत् पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः। इति अस्माकं क्रमे भावकर्मतिङ्प्रकरणस्यास्य पञ्चम एष पाठः सम्पन्नः अभूत्। अधुना तावत् अस्मत्क्रमे तिङन्ते भावकर्मतिङ्प्रकरणस्यास्य अग्रे कथयति व्याख्याता। गृधातोः अस्माभिः एवम् आशीर्लिङ्गं यावत् रूपाणि उक्तानि आसन्। लुङि इदानीं विशेषः कश्चन पठनीयः वर्तते। तत्र कथयति लुङि अगारि अगारिषाताम् अगीर्षाताम् अगरिषाताम् एवं खलु। अगारिषातामिति चिण्वदिटपक्षे, अगीर्षातामिति तदभावपक्षे, अगरिषातामिति ईटः ह्रस्वपक्षे एवं खलु त्रैरूप्यं भवति। इति सिद्धवत्कृत्याः किमाह तत्र लुङि ध्वमि चतुरधिकं शतमिति रूपाणि इति शेषः इति। लुङि ध्वमि नाम बहुवचने इति भावः एवं खलु। न तत्र पूर्वं लुङि अगारिषाताम् अगीर्षाताम् अगरिषाताम् इति आतामि परतः एव रूपाणि खलु। तर्हि सिद्धवत्कृत्याः ध्वमि कुतः उच्यते अत्र? तर्हि तत्र मध्यमपुरुषे अपि रूपाणि वक्तव्यानि खलु। अगारि अगारिषाताम् अगरिषाताम् बहुवचने अगारिषत अगरिषत सम्यक्। मध्यमपुरुषे अगारिष्ठाः अगारिषाथाम् अगारिढ्वम् इति एकविधानि रूपाणि। अपि च अगरिष्ठाः अगरिषाथाम् अगरिढ्वम् तदेव ध्वमिपरतः एव अत्र इदानीं रूपाणि उच्यमानानि सन्ति। उक्तं खलु गिरतेर्लुङि ध्वमि चतुरधिकं शतं नाम चतुरधिकं शतं रूपाणि भवन्ति अथवा चतुरुत्तरशतं रूपाणि भवन्ति। एवं रीत्या द्वित्वादिविकल्पपुरस्कारेण अस्माभिः संस्कृता इत्यत्र अष्टोत्तरशतं रूपाणि, तत्र अदमुमु यङ् इत्यादि रूपाणां पठनवेलायाम् अस्माभिः तत् शब्दाधिकारे क्वचित् पञ्चपञ्चाशदुत्तरपञ्चशतं रूपाणि साधितानि इति सर्वेपि विशेषाः अस्माभिः पूर्वं साधिताः। अत्रापि तदैव नाम एकत्रैव विकल्पादिकं पुरस्कृत्य बहूनि रूपाणि भवन्ति। कथयति तदेव उपपादयति। तथा हि इति मूले पश्यन्तु। तथा हि चिण्वदिटो दीर्घो न इत्युक्तम् एवं खलु। कथयति अगारिध्वमिति मूले अगारिध्वं कथयति गृ स ध्वम् इति स्थिते चिण्वदिटः वृद्धौ रपरत्वे धिच इति सलोपे रूपमिति भावः एवं खलु। नाम दीर्घो न भवति अगारिध्वम् इति। द्वितीये त्विटि
वृतो वा इति वा दीर्घः कथयति। द्वितीय नाम व्याख्याता कथयति चिण्वदिडभावपक्षे वलादिलक्षणे सिचः इति ऋकारस्य गुणेरपरत्वे धिज इति सलोपे वृतो वा इति दीर्घविकल्पे अगरिध्वम् अगरीध्वमिति रूपद्वयमिति इत्यर्थः। सम्यक्। तर्हि कति रूपाणि लब्धानि? त्रीणि लब्धानि खलु। एवं खलु। अगरीध्वम् अगरिध्वम् इति त्रीणि लब्धानि येषाम् इति मूले पश्यन्तु। येषां त्रयाणां लत्वं ढत्वं द्वित्वत्रयं चेति पञ्चवैकल्पिकानि इत्थं षण्णवतिः पश्यन्तु कथं भवन्ति पश्यन्तु। व्याख्याते येषां त्रयाणां मध्ये एकैकस्मिन् रेफस्य अचिविभाषा इति लत्वं। सम्यक्। लत्वं पूर्वं पठितमस्ति। विभाषेटः इति वा धस्य ढत्वं। सम्यक्। मूले यदुक्तं लस्य ढत्वं तथा धस्य तदादेशढस्य वस्य मस्य च द्वित्वत्रयम् इत्येवं पञ्चवैकल्पिकानि इत्यर्थः। सम्यक्। एवं खलु। ततः कथयति धवयोर्मस्य च अनचि च इति द्वित्वविकल्पः। एवं खलु। वकारस्य तु मयः इति पञ्चमीम् आश्रित्य यणो मयः द्वे वाच्ये इति द्वित्वविकल्पः इति विवेकः। धढयोः इति स्यात्। पूर्वं तत्र किञ्चित् अस्फुटं जातं वर्तते। धढयोः इति स्यात्। यतः अग्रे कथयति यद्यपि धढयोर्वस्य मस्य च द्वित्वचतुष्टयमिति वक्तुम् उचितं तथापि ढस्य धस्थानिकतया धढयोः एकत्वम् अभिप्रेत्य द्वित्वत्रयमित्युक्तिः इत्थमिति मूले पश्यन्तु। इत्थं षण्णवतिः कथयति। एवञ्च त्रयाणाम् येषां लत्वविकल्पे रेफवन्ति त्रीणि। सम्यक्। लकारवन्ति त्रीणि इति षट्। सम्यक्। एवं षट्सु धस्य विकल्पेन एकधानि षट् द्विधानि षड् इति 12। तथा रेफवत्सु त्रिषु लकारवत्सु च त्रिषु ढस्य द्वित्वविकल्पे एकढानि षट् द्विढानि च षड् इति 12। उभयेषां 12 मेलनेन 24। सम्यक्। येषु वस्य द्वित्वविकल्पे एकवानि नाम एकः वकारः येषाम् एकवानि 24 द्विवानि 24 इति 48। सम्यक्। येषु मस्य द्वित्वविकल्पे एकमानि 48 द्विमानि 48 इति 48 इत्यर्थः। एवं खलु। क्षन्तव्यं षण्णवतिः इत्यर्थः। नाम 48 धनम् 48 षण्णवतिः इत्यर्थः। सम्यक्। एवं खलु। परन्तु उक्ता संख्या खलु 4+100। एतावता षण्णवतिरेव आगतं खलु। तर्हि इतोपि 8 रूपाणि अपेक्षितानि खलु 4+100 इति यदि कर्तव्यं तदर्थम् अग्रे उच्यते लिङ्सिचोर् इति कथयति। लिङ्सिचोरात्मनेपदेषु इति विकल्पात् इडभावे उच्यति कित्वम्। एवं खलु। इत्त्वं रपरत्वं हलिचति दीर्घः इणशीध्वं लुङ्टां धोङ्गात् इति नित्यं ढत्वम् अगीर्ध्वम्। एवं खलु। तद्व्याख्याता बोधयति कथयति चिण्वदिडभावपक्षे वलादिलक्षणस्य इटो लिङ्सिचोरात्मनेपदेषु इति विकल्पितत्वात् अभावपक्षे उश्च इति सिचः कित्वात् गुणाभावे ऋत इत्त्वे रपरत्वे हलिच इति दीर्घे रेफादिणः परत्वात् इणशीध्वं लुङ्टां धोङ्गात् इति नित्यं धत्वे अर्गीढ्वम् अगीर्ढ्वमिति अस्ति मूले। अर्गीढ्वमिति व्याख्याता अस्तु। अर्गीढ्वमिति रूपमित्यर्थः। अगीर्ढ्वमिति अस्ति मूले। अस्तु। कथयति अग्रे ढवमानाम् इति। ढवमान कथयति ढस्य अचोरहाभ्याम् इति द्वित्वविकल्पे एकढं द्विढम् इति 2 रूपे। एवं खलु। तयोः वस्य यणोमयः इति द्वित्वविकल्पे एकवे द्विवे 2 एकं वकारं ययोः ते एकवे 2 द्विवे 2 इति 4। सम्यक्।
येषु चतुर्षु मस्य अनचि च इति द्वित्वविकल्पे एकमानि चत्वारि द्विमानि चत्वारि रूपाणि चत्वारीत्यष्टौ रूपाणि एवं खलु उक्तं खलु ढवमानां द्वित्वविकल्पेष्टौ कथयति षण्णवत्येति उक्तषण्णवत्या सह सङ्कलने उक्तासङ्ख्येति कथयति व्याख्याता कथयति उक्तषण्णवत्या अष्टानां मेलने सति या सङ्ख्या सिद्ध्यति सा चतुरुत्तरशतसङ्ख्या उक्ता इति ज्ञेयमित्यर्थः उक्तप्रक्रियां श्लोकेन सङ्गृह्णाति कथमिमानि रूपाणि लब्धानि इति एकं श्लोकं कृत्वा एकेन श्लोकेनापि अत्र सङ्ग्रहणं कुर्वन्नस्ति ग्रन्थकारः सम्यक् कथयति इड्दीर्घ इत्यादिना मूले पश्यन्तु इड्दीर्घः चिण्वदिट लत्तुं ढत्वं द्वित्वत्रिकं तथा इत्यष्टानां विकल्पेन चतुर्भिरधिकं शतं कथयति व्याख्याता कथयति वलादिलक्षणः इट् मूले श्लोके यः इट् उक्तः तस्य अर्थः वलादिलक्षणः इट् व्रूतो वा इति दीर्घः विकल्पेन दीर्घः भवति अजन्तलक्षणः चिण्वदिट् स्यसि च सियुटतासिषु इत्यनेन अचिविभाषा इति लत्वं वहाशेटः इति ढत्वं ढवमानां द्वित्वत्रिकमित्यष्टानां विकल्पनात् चतुरधिकं शतं रूपाणि इत्यर्थः ढवमानां द्वित्वविकल्पः च कथं भवति इति सर्वम् उक्तमेव व्याख्यात्रा सरलीकृत्य सर्वमपि सम्यक् अतः अयमपि नाम बहूनि रूपाणि लभ्यन्ते इति नाम शतादूर्ध्वं रूपाणि लभ्यन्ते इति एतादृशं तृतीयं स्थलम् अस्माभिः कौमुद्यां दृष्टं संस्कृत इत्यत्र शब्दाधिकारे एकत्र च भावकर्मतिङ् प्रकरणे प्रकृते गीर्ध्वम् इत्यत्र च एवं खलु एतद् भवन्तः इतोपि स्पष्टतायै भवन्तः अथवा वयम् इतोपि स्पष्टतायै क्रमशः एकत्र लेखन्या पुस्तिकायां लिखामः यदि तर्हि इतोपि तत्र स्पष्टता जायते सम्यक् अग्रे कथयति शम्यते मोहो मुकुन्देन इत्यत्र प्रक्रियां दर्शयति हेतुमण्यन्तादिति मूले पश्यन्तु हेतुमण्यन्तात् कर्मणि लः कर्मणि लकारः कथयति शमधातोः हेतुमण्णौ शम् इ उपधा वृद्धौ शाम इ अमन्तत्वेन मित्वात् ह्रस्वे शमीत्यस्मात् कर्मणि लः न तु भावे कुतः हेतुमण्यन्तस्य सकर्मकत्वनियमादिति भावः हेतुमण्यन्ताः धातवः सर्वदापि ते मूलावस्थायाम् अकर्मकाः सन्ति चेदपि अकर्मकाः एव भवन्ति इति भावः सम्यक् कथयति यक् अणिलोपः नाम कथयति तञ् कृते सार्वधातुके यक् इत्यनेन इति शेषः अणिलोपः इति अणेरणिरित्यनेन इति शेषः अतः शम्यते इति भवति तर्हि तत्र आम् कः धातुः शमु इति धातुः खलु स्वीकृतः अत्र उपशमार्थकः तर्हि शम्यते शम्येते शम्यन्ते शम्यसे शम्येथे शम्यध्वे शम्ये शम्यावहे शम्यामहे इति लटि लिटि कथं रूपाणि स्युः इति चेत् आं तत्र किमेतदुच्यते यत्त्वाभ्यासलोपो द्रष्टव्यो खलु शेमे शेमाते शेमिरे शेमिषे शेमाथे शेमिध्वे शेमे शेमिवहे शेमिमहे सम्यक् लुटि तु कश्चन विशेषः अग्रे उच्यमानः वर्तते कथयति लुटितासि शमि ईता इति स्थिते अमन्तत्वेन अमन्तत्वमस्ति खलु शम् इति धातुः मित्वात् नित्यम् उपधारस्वे प्राप्ते जनीजृषमन्त इत्यादिकं सूत्रमस्ति खलु अमन्तानामपि मित्वं भवति जनीजृष सुरञ्जोमन्ताश्च इति पूर्वं पठितं खलु गणसूत्रं
चुरादु एवं खलु नित्य उपधारस्वे प्राप्ते तत्र पक्षे दीर्घोऽपि अपेक्षितः इति एतदर्थम् अग्रे सूत्रम् आरभ्यते। सूत्रञ्च वर्तते एवं किं चिण्णमुलोः इति। तत्र चिण्णमुलोर्दीर्घोऽन्यतरस्य एवं भवति सूत्रम्। सूत्रे चिण्णमुलोः इति सप्तम्यन्तं सप्तमीविभक्तेः द्विवचनान्तं रूपं भवति। दीर्घः इति तु प्रथमान्तं भवति। अन्यतरस्याम् इति च प्रथमान्तमेव तत्र पदं भवति। समीचीनं। ततः नैव विभक्तिप्रतिरूपकम् अव्ययं भवति। अस्तु, व्याख्याता कथयति दोषोऽणौ इत्यतः णौ इति ऊदुपधायागोः इत्यस्मात् उपधायाः इति मितां ह्रस्वः इत्यतः मिताम् इति जानो वर्तते तदाह चिण्परे इत्यादिना एवं खलु। सूत्रार्थः द्रष्टव्यः। चिण्परे णमुल्परे च णौ, चिण्परः यस्मात् णमुल्परः च यस्मात्, नाम चिण् परतः भवेत् यस्मात् णिचः, तादृशः णिच्। णमुल्परे च णौ, नाम णमुल् परतः भवेत् यस्मात् णिचः, तादृशः णिच्। णौ मिताम् उपधायाः दीर्घः वा स्यात्, नाम ये ये मितः सन्ति पूर्वमुक्ताः तेषां दीर्घः विकल्पेन भवति एवं खलु। कथयति नन्विह दीर्घग्रहणं व्यर्थं चिण्णमुलोरन्यतरस्याम् इत्येतावदैव मितां ह्रस्वः इति पूर्वसूत्रादनुवृत्तस्य ह्रस्वस्य विकल्पे दीर्घविकल्पस्य सिद्धेः इत्यतः प्रकृतो मितां। मूले कथयति प्रकृतः मितां ह्रस्वः एव न तु विकल्पितः। ण्यन्ताण्णौ ह्रस्वविकल्प असिद्धेः, ह्रस्वविकल्पासिद्धेः एवं खलु। तद् व्याख्याता कथयति प्रकृतो मितां ह्रस्व एव तु न विकल्पितः। मितां ह्रस्वः एव तु न विकल्पितः, कुतः ण्यन्ताण्णौ ह्रस्वविकल्पा सिद्धेः। कथयति व्याख्याता कुत इत्यतः ण्यन्ताण्णौ इति कथयति शमधातोर्ण्यन्ताण्णौ पूर्वणेर्लोपे लुटि तासि ण्यन्तस्य अजन्तत्वात् चण्वदिटि तस्य आभीयत्वेन सिद्धतया अनिटीति निषेधाभावान्निलोपे दीर्घविकल्पे सति शमिता शामितेति रूपद्वयमिष्यते एवं खलु। ह्रस्वविकल्पस्य विधौ तु ह्रस्वविकल्पो न स्यात्। किं कथयति ह्रस्वविकल्पस्य विधौ तु ह्रस्वविकल्पो न स्यात्। प्रथम अणिलोपस्य अचः परस्मिन् इति स्थानिवत्वेन व्यवहिततया चिण्परक णिपरकत्वाभावादित्यर्थः एवं खलु। अतः प्रकृते दीर्घग्रहणम् अपेक्षितं। दीर्घग्रहणस्य अत्र प्रयोजनमुक्तं वर्तते। कथयति अग्रे व्याख्याता किं कथयति पश्यामः। प्रथमणिलोपस्य नैव किं कथयति दीर्घविकल्पविधौ तु न दोष इत्यत आह दीर्घविधौ हि णिचो लोपः न स्थानिवत् दीर्घः सिद्ध्यति, स्थानिवदिति दीर्घः सिद्ध्यति। कथयति दीर्घविकल्पविधौ व्याख्याता कथयति दीर्घविकल्पविधौ हि प्रथमस्य णिचो लोपः न स्यात् न स्थानिवत्, कुतः दीर्घविधौ स्थानिवत्वनिषेधः केन न पदान्तद्विरवचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चरविधिषु इत्यनेन अतोऽत्र दीर्घविकल्पः सिद्ध्यति एवं खलु। ह्रस्वविधौ तु प्रथमणिलोपस्य स्थानिवत्वं दुर्वारं, तत्र स्थानिवत्वनिषेधः भावादित्यर्थः, नाम तत्र स्थानिवद्भावस्य निषेधः नास्ति, अतः दीर्घग्रहणम् अपेक्षितम् इत्युच्यते। समीचीनम्। अग्रे कथयति भाष्येत्विति मूले भाष्ये तु पूर्वत्रासिद्धेन स्थानिवत् इति अवष्टभ्य द्विर्वचनसवर्णानुस्वारदीर्घजश्चरः प्रत्याख्याताः एवं खलु।
तत्र व्याख्याता कथयन् अस्ति, भाष्यविवरणं व्याख्याता कथयन् अस्ति। पश्यन्तु, नपदान्तसूत्रस्थभाष्ये तु पूर्वत्रासिद्धेन स्थानिवत् इत्येव सिद्धत्वात् नपदान्तसूत्रे द्विर्वचनसवर्णानुस्वारदीर्घजश्चरः प्रत्याख्याताः। सुधिपास्य इत्यत्र अनिच इति दुर्वचनस्य शिण्ढी इत्यत्र नश्च इत्यनुस्वारस्य ये परसवर्णः इति परसवर्णस्य च प्रतिदीवन इत्यत्र हलिच इति दीर्घस्य सग्धिरित्यत्र झलाञ्चर्जसि इति जष्टस्य जक्षतुरित्यत्र खलिच इति चर्तस्य च पूर्वत्र सिद्धीयत्वादित्यर्थः। एवं खलु प्रत्याख्याताः वर्तन्ते खलु। तत्र भाष्ये इति उक्तं खलु, अवष्टभ्य नाम पूर्वत्रासिद्धे न स्थानिवत् इति उक्त्वा अथवा इति प्रतिपाद्य इति उपस्थाप्य इति एतादृशः अर्थः तत्र, अथवा एतेन अपेक्षितसिद्धान्तानां रक्षणेन इति अवष्टभ्यति क्रियापदेन अत्र अवगन्तव्यम्। एवं खलु। अस्तु, अग्रे कथयति, ननु ण्यन्ताण्णौ चिण्णमुलोः दीर्घोऽन्यतरस्याम् इति दीर्घे कर्तव्ये प्रथमणिलोपस्य स्थानिवत्वं दुर्वारम्। चिण्णमुलोः इति दीर्घस्य पूर्वत्र सिद्धीयत्वाभावात्। एवं खलु। ततश्च प्रथमणि च व्यवहितत्वात् दीर्घानापत्तिः, दीर्घस्य अनापत्तिः नाम प्राप्तिः न भवति इति। एवञ्च तत्र दीर्घे कर्तव्ये स्थानिवत्वनिवारणाय दीर्घग्रहणस्य आवश्यकत्वात् कथं दीर्घग्रहणप्रत्याख्यानं नाम भाष्यप्रत्याख्यानं कृतं तत् कथं युज्यते इत्यतः णाविति मूले पश्यन्तु, णाविति जातिपरो निर्देशः कथयति। चिण्णमुलोर्दीर्घोऽन्यतरस्यामिति दीर्घविधौ चिण्परे णमुल्परे च णौ इत्यत्र णाविति णित्वजातिप्रधानो निर्देशः। चिण्णमुलपरकर्णित्वजातौ परतिथि इति लभ्यते। णित्वजातिश्च णिद्वये अस्तीति प्रथमणेः स्थानिवत्वेऽपि दीर्घः निर्वाधः इति पदान्तसूत्रे दीर्घग्रहणप्रत्याख्यानभाष्यस्य आशयः इत्यर्थः। एवं खलु। वा तदिदं सर्वमपि दीर्घग्रहणस्य ण्यन्ताण्णौ प्रयोजनं भवति। सामान्यतया तु प्रयोजनं नास्ति, ण्यन्ताण्ण्यौ प्रयोजनं भवति। एवं किल। ण्यन्ताः प्रयोगाः अपि सम्भवन्ति खलु। तत्र एतादृशः चोरयति इत्यादिषु पठितम् अस्माभिः खलु, ण्यन्ताण्णौ। एवं खलु। अपि च सन्नन्तान्न सनिष्यते इत्यादिषु तु तत्र कारिका पठिता खलु अस्माभिः सन्प्रकरणस्यन्ते शैषिकान् मधुवर्थीया छैषिको मधुवर्थिकः स्वरूपप्रत्ययो नेष्टः सन्नन्तान्न सनिष्यते। तत्र ण्यन्तन्न भवति इति तु न पठितं खलु अस्माभिः। वा न वा। परन्तु सन्नन्तात् सन् अथवा शैषिकान् मधुवर्थीयात् शैषिको मधुवर्थिकः न भवति इत्यादिकं सर्वम् अस्ति, तत्सर्वम् अस्ति। परन्तु ण्यन्ताण्णौ तु भवितुम् एव अर्हति। अतः तत्रैव इदमुक्तं ह्रस्वविकल्पस्य असिद्धिः भवति, अपेक्षितः तत्रापि ह्रस्वविकल्पः इत्युक्तम्। अतः ण्यन्ताण्णौ दीर्घग्रहणस्य प्रयोजनं भवति इति आहत्य एतावता अस्माभिः एतेन विवेचनेन अत्र ज्ञातम्। सम्यक्। ततः अग्रे अधुना पठामः। शामिता शमितेति कथयति। शमधातोर्ण्यन्ताल्लुटितासि चिण्वदिति दीर्घविकल्पः। एवं खलु। वा न वा। चिण्वदिति सति चिण्णमुलोर्दीर्घोऽन्यतरस्यामित्यनेन दीर्घविकल्पः। दीर्घपक्षे शामिता शामितारौ शामितारः शामितासे शामितासाथे शामिताद्वे शामिताहे शामितास्वहे शामितास्महे। दीर्घभावपक्षे शमिता शमितारौ शमितारः शमितासे शमितासाथे शमिताद्वे शमिताहे शमितास्वहे शमितास्महे। इमानि रूपाणि भवन्ति। इतोपि एकं रूपम् अत्र भवति शमयिता कथयति।
चिण्वत्वाभावे वलादिलक्षणे इति रूपं कथं तर्हि शमयिता शमयितारो शमयितारः शमयितासे शमयितासाथे शमयिताद्भे शमयिताहे शमयितास्वहे शमयितास्महे एवं खलु। ततः मूले लृटि अपि त्रीणि रूपाणि दत्तानि सन्ति। किं? शामिष्यते शमिष्यते शमयिष्यते इत्यादीनि रूपाणि सन्ति। चिण्वदिट् पक्षे चिण्णमलोर्दीर्घोऽन्यतरस्यामित्यनेन दीर्घपक्षे शामिष्यते शामिष्येते शामिष्यन्ते शामिष्यसे शामिष्येथे शामिष्यध्वे शामिष्ये शामिष्यावहे शामिष्यामहे इति इमानि रूपाणि भवन्ति। सम्यक्। ततः ह्रस्वपक्षे शमिष्यते शमिष्येते शमिष्यन्ते शमिष्यसे शमिष्येथे शमिष्यध्वे शमिष्ये शमिष्यावहे शमिष्यामहे। चिण्वदिडभावपक्षे नाम अभावपक्षे शमयिष्यते शमयिष्येते शमयिष्यन्ते शमयिष्यसे शमयिष्येथे शमयिष्यध्वे शमयिष्ये शमयिष्यावहे शमयिष्यामहे इति इमानि रूपाणि भवन्ति। अग्रे कथयति। अग्रे एषः तु शमधातोः ञान्तस्य चर्चां कर्तुम् आरब्धवान् ग्रन्थकारः। अस्माभिः अन्यानि अपि रूपाणि वक्तव्यानि खलु। शमधातोः तर्हि इदानीं तत्र लोटि रूपाणि वदामः। शम्यतां शम्येतां शम्यन्तां शम्यस्व शम्येथां शम्यध्वं शम्यै शम्यावहै शम्यामहै लङि अशम्यता अशम्येताम् अशम्यन्त अशम्यथाः अशम्येथाम् अशम्यध्वम् अशम्ये अशम्यावहि अशम्यामहि। ततः विधिलिङि शम्येता शम्येयातां शम्येरन् शम्येथाः शम्येयाथां शम्येध्वं शम्येय शम्येवहि शम्येमहि। ततः आशीर्लिङि तत्र चिण्वदिटपक्षे तत्रापि चिण्णमलोर्दीर्घोऽन्यतरस्यामित्यनेन दीर्घपक्षे शामिशीष्ट शामिशीयास्तां शामिशीरन् शामिशीष्ठाः शामिशीयास्थां शामिशीढ्वं शामिशीय शामिषीवहि शामिषीमहि। ह्रस्वपक्षे शमिशीष्ट शमिशीयास्तां शमिशीरन् शमिशीष्ठाः शमिशीयास्थां शमिशीढ्वं शमिषीय शमिषीवहि शमिषीमहि। चिण्वदिडभावपक्षे शमयिशीष्ट शमयिशीयास्तां शमयिशीरन् शमयिशीष्ठाः शमयिशीयास्थां शमयिशीढ्वं शमयिषीय शमयिषीवहि शमयिषीमहि इति इमानि रूपाणि भवन्ति। लुङि अशमि तत् चिण्वदभावपक्षे अशमि अशमिषाताम् अशमिषत अशमिष्ठाः अशमिषाथाम् अशमिढ्वम् अशमिषि अशमिष्वहि अशमिष्महि। चिण्वदिडभावपक्षे अशमयीषाताम् अशमयीषाताम् अशमयीषत अशमयिष्ठाः अशमयीषाथाम् अशमयिढ्वम् अशमयिषि अशमयिष्वहि अशमयिष्महि। लृङि चिण्वद्भावपक्षे तत्रापि चिण्णमलोर्दीर्घोऽन्यतरस्यामित्यनेन दीर्घपक्षे अशामिष्यत अशामिष्येताम् अशामिष्यन्त अशामिष्यथाः अशामिष्येथाम् अशामिष्यध्वम् अशामिष्ये अशामिष्यावहि अशामिष्यामहि। ह्रस्वपक्षे अशमिष्यत अशमिष्येताम् अशमिष्यन्त अशमिष्यथाः अशमिष्येथाम् अशमिष्यध्वम् अशमिष्ये अशमिष्यावहि अशमिष्यामहि। लृङि अशमिष्यत अशमिष्येताम् अशमिष्यन्त अशमिष्यथाः अशमिष्येथाम् क्षन्तव्यः। चिण्वदिडभावपक्षे अशमिष्यत अशमिष्येताम् अशमिष्यन्त अशमिष्यथाः अशमिष्येथाम् अशमिष्यध्वम् अशमिष्ये अशमिष्यावहि अशमिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे कः विशेषः इति पश्यामः। कथयति शं धातोर्ञङि शंशम्य इत्यस्मात् हेतुमण्णौ यस्य हरः इति यकारलोपे अतो लोपे शंशमि इत्यस्मात् नाम यन्तात् हेतुमण्यन्तात् अयम्
अग्रे प्रयोगः नाम तद् कर्मणि प्रयोगः सम्यक् तत्र कथयन्नस्ति किम् पुनः पठामि शमधातोर्यङि शंशम्य इत्यस्मात् शंशम्येति यङन्तं भवति खलु तस्मात् हेतुमण्णौ यस्य हल इति अकारलोपे अतो लोपेति अकारलोपे शंशमि इति धातुः जायते तत्र कथयति व्याख्यातः शंशमि इत्यस्मात् कर्मलकारे णिलोपे शंशम्यते इति रूपमित्यर्थः मूले उक्तं खलु शंशम्यते इति रूपाणि वदामः लटि शंशम्यते शंशम्येते शंशम्यन्ते शंशम्यसे शंशम्येथे शंशम्यध्वे शंशम्ये शंशम्यावहे शंशम्यामहे समीचीनं लिटि तु क्रीं लिटि शंशमान् चक्रे यस्य हलः इत्यादिकं स्मर्तव्यं शंशमान् चक्रे शंशमान् चक्राते शंशमान् चक्रिरे शंशमान् चक्रिषे शंशमान् चक्राते शंशमान् चक्रिड्वे शंशमान् चक्रे शंशमान् चक्रिवहे शंशमान् चक्रिमहे असिलिटि शंशमामास शंशमामा नैव भूलिटि आदौ शंशमां बभूव शंशमां बभूवतुः शंशमां बभूवुः शंशमां बभूविथ शंशमां बभूवथुः शंशमां बभूव शंशमां बभूव शंशमां बभूविव शंशमां बभूविम असिलिटि शंशमामास शंशमामासतुः शंशमामासुः शंशमामासिथ शंशमामासतुः शंशमामास शंशमामास शंशमामासिव शंशमामासिम इति इमानि रूपाणि भवन्ति लुटि त्रैरूप्यम् अग्रे दृश्यमानं वर्तते शंशामित शंशमितेति इति चिण्वदिडभावपक्षे कथयति चिण्णमलोः इति दीर्घविकल्पः सम्यक् शंशामिता शंशामितारौ शंशामितारः शंशामितासे शंशामितासाथे शंशामिताध्वे शंशामिताहे शंशामितास्वहे शंशामितास्महे एवं खलु दीर्घभावपक्षे शंशमिता शंशमितारौ शंशमितारः शंशमितासि शंशमितासे शंशमितासाथे शंशमिताध्वे शंशमिताहे शंशमितास्वहे शंशमितास्महे चिण्वदिडभावपक्षे शंशमयिता व्याख्यातः चिण्वत्वाभावे बलादिलक्षणे इति रूपं शंशमयिता शंशमयितारौ शंशमयितारः शंशमयितासे शंशमयितासाथे शंशमयिताध्वे शंशमयिताहे शंशमयितास्वहे शंशमयितास्महे एवं खलु ततः अग्रे लकारो भवति लृट् तत्र चिण्वद्भावपक्षे चिण्णमलोर्दीर्घोन्नकृतमित्यनेन दीर्घपक्षे च शंशामिष्यते शंशामिष्येते शंशामिष्यन्ते शंशामिष्यसे शंशामिष्येथे शंशामिष्यध्वे शंशामिष्ये शंशामिष्यावहे शंशामिष्यामहे दीर्घः भावपक्षे शंशमिष्यते शंशमिष्येते शंशमिष्यन्ते शंशमिष्यसे शंशमिष्येथे शंशमिष्यध्वे शंशमिष्ये शंशमिष्यावहे शंशमिष्यामहे सम्यक् ततः चिण्वदिडभावपक्षे शंशमयिष्यते शंशमयिष्येते शंशमयिष्यन्ते शंशमयिष्यसे शंशमयिष्येथे शंशमयिष्यध्वे शंशमयिष्ये शंशमयिष्यावहे शंशमयिष्यामहे सम्यक् लोटि शंशम्यतां शंशम्येतां शंशम्यन्तां शंशम्यस्व शंशम्येथां शंशम्यध्वं शंशम्यै शंशम्यावहै शंशम्यामहै लङि अशंशम्यत अशंशम्येताम् अशंशम्यन्त अशंशम्यथाः अशंशम्येथाम् अशंशम्यध्वम् अशंशम्ये अशंशम्यावहि अशंशम्यामहि विद्रिङि शंशम्येत शंशम्येयातां शंशम्येरन् शंशम्येथाः शंशम्येयाथां शंशम्येध्वं शंशम्येय शंशम्येवहि शंशम्येमहि लुङि अनैव आशीलिङि चिण्वदिट्टपक्षे तत्रापि चिण्णमनोर्दीर्घोन्नकृतमित्यनेन दीर्घपक्षे शंशामिशीष्ट शंशामिषीयास्तां शंशामिषीरन् शंशामिशीष्ठाः शंशामिषीयास्तां शंशामिषीध्वं शंशामिषीय शंशामिषीवहि शंशामिषीमहि ह्रस्वपक्षे शंशमिशीष्ट शंशमिषीयास्तां शंशमिषीरन् शंशमिशीष्ठाः शंशमिषीयास्तां शंशमिषीध्वं शंशमिषीय शंशमिषीवहि शंशमिषीमहि चिण्वदिडभावपक्षे शंशमयिशीष्ट शंशमयिषीयास्तां शंशमयिषीरन् शंशमयिशीष्ठाः शंशमयिषीयास्तां शंशमयिषीध्वं शंशमयिषीय शंशमयिषीवहि शंशमयिषीमहि लुङि
चिण्वदपक्षे अशंशमि अशंशमिषाताम् अशंशमिषत अशंशमिष्ठाः अशंशमिषाथाम् अशंशमिढ्वम् अशंशमि अशंशमिष्वहि अशंशमिष्महि अशंशमिषि अशंशमिष्वहि अशंशमिष्महि इडभावपक्षे अशंशमि एवं किल अथवा अशंशि अशंशमि अशंशमयिषाताम् अशंशमयिषत अशंशमिष्ठाः अशंशमयिषाथाम् अशंशमयिध्वम् अशंशमयिषि अशंशमयिष्वहि अशंशमयिष्महि इति स्युः इति चिन्तयामि। परिष्करणीयं भवद्भिः यदि दोषः स्यात्। लृङि चिण्वदिटपक्षे चिण्णमनोर्दीर्घोन्नतसामित्यनेन दीर्घपक्षे च अशंशामिष्यत अशंशामिष्येताम् अशंशामिष्यन्त अशंशामिष्यथाः अशंशामिष्येथाम् अशंशामिष्यध्वम् अशंशामिष्ये अशंशामिष्यावहि अशंशामिष्यामहि। ह्रस्वपक्षे अशंशमिष्यत अशंशमिष्येताम् अशंशमिष्यन्त अशंशमिष्यथाः अशंशमिष्येथाम् अशंशमिष्यध्वम् अशंशमिष्ये अशंशमिष्यावहि अशंशमिष्यामहि। लृङि अशंशमयिष्यत अशंशमयिष्येत् क्षन्तव्यः। लृङि उच्यमानानि एव सन्ति, परन्तु चिण्वदिडभावपक्षे अशंशमयिष्यत अशंशमयिष्येताम् अशंशमयिष्यन्त अशंशमयिष्यथाः अशंशमयिष्येथाम् अशंशमयिष्यध्वम् अशंशमयिष्ये अशंशमयिष्यावहि अशंशमयिष्यामहि इत्यादीनि रूपाणि अत्र भवन्ति। समीचीनं। ततः अग्रे उच्यते भाष्यमते त्विति मूले उक्तं खलु यङ्लुङन्ताण्निच्यप्येवमेव यङ्लुङन्ताद् णिचि सति अपि एवमेव रूपाणि भवन्ति, रूपे भेदो न भवति इति भावः। कथयति भाष्यमते त्विति मूले उक्तं खलु। भाष्यमते तु व्याख्याता कथयति नपदान्तसूत्रे दीर्घग्रहणप्रत्याख्यानपरभाष्यमते त्वित्यर्थः। यङन्तादिति मूले पश्यन्तु। यङन्तात् चिण्वदिटि दीर्घो नास्ति इति विशेषः कथयति। ण्यन्तादिति विशेषः नाम ण्यन्तादपि ण्यन्तात् एवं खलु कथयति। ण्यन्ताण्णिचि यलोपे अल्लोपे च कृते शंशमीत्यस्माल्लुटि तासि चिण्वदिटि कृते तस्य असिद्धत्वान् निलोपे शंशमितेत्यत्र अल्लोपस्थानिवत्वेन णिचपरकत्वाभावात् चिण्णमलोर्दीर्घोऽन्यतरस्याम् इति दीर्घो नास्ति। भाष्ये मते नपदान्तसूत्रे दीर्घग्रहणाभावेन स्थानिवत्वनिषेधाभावादित्यर्थः। एवं खलु इति विशेषः। व्यत्यासं दर्शयन्नस्ति अस्ति वा न वा इति। यङ्लुङन्तात् यङन्तात् च अग्रे कथयति शम्यते मुनिना मूले अस्ति खलु। ण्यन्तत्वाभावे शम्यते मुनिना कथयति। अकर्मकत्वात् भावे ल इति भावः। तदा चेत् भावे एव प्रयोगः भवति इति भावः। तदा द्विवचनं बहुवचनं मध्यमपुरुषः उत्तमपुरुषो वा नास्ति। एवं खलु तत्रापि लुङि विशेषः वक्ष्यते। एवं खलु तत्र आदौ आशीलिङ्गं यावत् रूपाणि वदामः। शम्यते इति लिटि शेमे, लुटि शमिता, लृटि शमिष्यते, लोटि शम्यतां, लङि अशम्यत, विधिलिङि शम्येत, आशीलिङि शमिशीष्ट। अग्रे अत्र कश्चन विशेषः उच्यमानः वर्तते। सूत्रम् अस्ति, तत् सूत्रमादौ पठामः। किं कथयति? आम् नोदात्तोपदेशस्य मान्तस्य नाचमेः नोदात्तोपदेशस्य मान्तस्यानाचमेः इत्यस्ति। साप्तमिकम् अङ्गाधिकारस्थम् इदं सूत्रं भवति। तद् भावेशं धातोः एवं खलु अण्यन्तस्य भावे ण्यन्तत्वा
नाम णिच् न भवति तर्हि तु अयं धातुः अकर्मकः एव खलु। अतः तस्य लुङि विशेषः उच्यमानः अस्ति। सूत्रे अत्र प्रथमं पदं भवति न, तत्तु अव्ययपदं भवति। द्वितीयं भवति उदात्तोपदेशस्य, षष्ठीविभक्तेः एकवचनान्तं भवति। मान्तस्य इत्यपि षष्ठीविभक्तेः एकवचनान्तं भवति। अनाचमेः इत्यपि षष्ठीविभक्तेः एकवचनान्तं भवति। सम्यक् व्याख्याता कथयति मृजेर्वृद्धिः इत्यतः वृद्धिरिति, एवं खलु। अत उपधायाः इत्यतः उपधायाः इति, अचुण्यणिति इत्यतः ण्यणितीति। आतो युक्तिण् कृतोः इत्यतः चिण् कृतोः इति चानुवर्तते। तत्र ण्यणितीति कृतैव विशेषणं, न तु चिणः अव्यभिचारात्, यतः चिण् तु आदौ एव णित् वर्तते। तदाह उपधाया इत्यादिना सूत्रार्थः द्रष्टव्यः। उपधायाः सूत्रार्थ उपधायाः वृद्धिर्न स्यात्। ङिति णिति कृति च कस्य उपधायाः, शेषपूर्णेन सूत्रार्थः उच्यमानः अस्ति खलु। उपधायाः इत्यादिना व्याख्याता कथयति अनुदात्तोपदेशाः सङ्गृहीताः। उपदेशावस्थायाम् उदात्ताः मकारान्ताः च ये धातवः, उदात्तमकारान्ताः ये धातवः वर्तन्ते तेषाम् उपधायाः वृद्धिः न भवति, एवं खलु। मान्तस्य अनाचमेः उपसर्गपूर्वकस्य चम् इति धातुं विहाय इति भावः। सम्यक् व्याख्याता अनुदात्तोपदेशः सङ्गृहीतः पूर्वं कारिकाभिः। ततोऽन्यः सर्वोऽपि धातुः उदात्तोपदेशः समीचीनम्। आङ्पूर्वश्चमिः आचमिः तद्वर्जस्य इत्यर्थः। अशमी तद् अचुण्यणिति इत्यनेन प्राप्ता विद्धिः अत्र निषिद्धा इति भावः। अशमि भावलकारः इति कृत्वा एकवचनमेव लुङि अपि, एवं खलु। लृङि अशमिष्यत इति इमानि रूपाणि भवन्ति। सम्यक् अग्रे गच्छति अदमि इति। कः धातुः? दमु उपशमने अकर्मकः। तदेव व्याख्याता कथयति शं धातोर्दं धातोश्च लुङि चिणि अतोपधाया इति वृद्धिः न। अस्तु, तर्हि अन्यानि रूपाणि कथं? लटि दम्यते, लिटि देमे, लुटि दमित, लृटि दमिष्यते, लोटि दम्यत, लङि अदम्यत, विधिलिङि दम्येत, आशीलिङि दमिशीष्ट, लुङि अदमि। अत्रापि चिणि परतः उपधादीर्घः प्राप्तः, परन्तु नोदात्तोपदेशस्य मान्तस्य नाचमेः इत्यनेन सः उपधादीर्घः निषिद्धः। लृङि च अदमिष्यत इति रूपाणि भवन्ति। सम्यक् अग्रे कथयति उदात्तोपदेशस्य इति किम्? अगामि कथयति गमेः अनुदात्तोपदेशत्वादिति भावः। अतः प्रकृते तु अयं निषेधः न प्रवर्तते इति भावः। सम्यक् एवं खलु। प्रत्युदाहरणमिदं तथापि रूपाणि वदामः। लटि गम्यते गम्येते अपि च अयं सकर्मकः धातुः इति कृत्वा अत्र तु द्विबहुत्वमपि भविष्यति, मध्यमोत्तमत्वमपि भविष्यति। गम्यते गम्येते गम्यन्ते गम्यसे गम्येथे गम्यध्वे गम्ये गम्यावहे गम्यामहे लिटि जग्मे जग्माते जग्मिरे जग्मिषे जग्माथे जग्मिध्वे जग्मे जग्मिवहे जग्मिमहे लुटि गन्ता गन्तारो गन्तारः गन्तासे गन्तासाथे गन्ताध्वे गन्ताहे गन्तास्वहे गन्तास्महे लृटि गंस्यते गंस्येते गंस्यन्ते गंस्यसे गंस्येथे गंस्यध्वे गंस्ये गंस्यावहे गंस्यामहे लोटि गम्यतां गम्येतां गम्यन्तां गम्यस्व गम्येथां गम्यध्वं गम्यै गम्यावहै गम्यामहै लङि अगम्यत अगम्येताम् अगम्यन्त अगम्यथाः अगम्येथाम् अगम्यध्वम् अगम्ये अगम्यावहि अगम्यामहि विधिलिङि
गम्येतागम्येयातां गम्येरन् गम्येथाः गम्येयाथां गम्येद्धं गम्येया गम्ये वहि गम्ये मही आशिली गंसीष्ठगंसीयास्तां गंसीरन् गंसीष्ठाः गंसीयास्थां गंसीध्वं गंसीया गंसी वहि गंसी मही लुङि आगामि इति दत्तं सम्यक् उदात्तोपदेशत्वमस्य नास्ति अतः अचुङ् इत्यस्य प्रवृत्तिः अत्र भवत्येव तस्य निषेधः तत्र नोदात्तोपदेशस्य मान्तस्य नाचमेः इति न प्रवर्तते भावः सम्यक् अतः अगामि अगंसाताम् अगंसता अगंस्थाः अगंसाथाम् अगन्धम् अगंसि अगंस्वहि अगंस्महि लुङि अगंस्यता अगंस्येताम् अगंस्यन्त अगंस्यथाः अगंस्येथाम् अगंस्यद्धम् अगंस्ये अगंस्यावहे अगंस्ये अगंस्यावहि अगंस्यामहि अकर्मकः खलु अयं धातुः अस्तु अग्रे मान्तस्य किम् अवादि इत्युक्तं कथयति वदधातुर्नमान्त इति भावः अन्ये सर्वेपि गुणाः सन्ति परन्तु अयं तावत् मान्तत्वं न भजते अतः प्रकृते अपि निषेधः न प्रवर्तते दीर्घो भवत्येव इति भावः रूपाणि वदामः सर्वाणि अपि अत्र तु यद्यपि अवादि इत्येव अस्ति तथापि अन्यानि अपि वदामः तत्र लटि उद्यते उद्येते उद्यन्ते उद्यसे उद्येथे उद्यध्वे उद्ये उद्यावहे उद्यामहे लिटि ऊदे ऊदाते ऊदिरे ऊदिशे ऊदाथे ऊदिध्वे ऊदिध्वे ऊदे ऊदिवहे ऊदिमहे लृटि वदिता वदितारौ वदितारः वदितासे वदितासाथे वदिताध्वे वदिताहे वदितास्वहे वदितास्महे लृटि वदिष्यते वदिष्येते वदिष्यन्ते वदिष्यसे वदिष्येथे वदिष्यध्वे वदिष्ये वदिष्यावहे वदिष्यामहे लोटि उद्यताम् उद्येताम् उद्यन्ताम् उद्यस्व उद्येथाम् उद्यध्वम् उद्यै उद्यावहि उद्यामहे लङि औद्यता उद्येताम् औद्यन्ता उद्यथाः उद्येथाम् औद्यध्वम् औद्ये औद्यावहि औद्यामहे विधिनि उद्येता उद्येयाताम् उद्येरन् उद्येथाः उद्येयाथाम् उद्येध्वम् उद्येया उद्येवहि उद्येमहि आशिनि वदिशीष्ठवदिशीयास्तां वदिशीरन् वदिशीष्ठाः वदिशीयास्थां वदिशीध्वं वदिशीय वदिशी वहि वदिशीमहि लुङि अवादि अवादिषाताम् अवादिशत अवादिष्ठाः अवादिशाथाम् अवादिष्ठम् अवादिशि अवादिष्वहि अवादिष्महि लृङि अवदिष्यता अवदिष्येताम् अवदिष्यन्त अवदिष्यथाः अवदिष्येथाम् अवदिष्यध्वम् अवदिष्ये अवदिष्यावहि अवदिष्यामहि इति इमानि रूपाणि भवन्ति आचामि इति मूले पश्यन्तु अनाचमेः किम् आचामि इति कथयति अनाचमेः इत्युक्तेः नोपधः वृद्धिरिति इति निषेधः एवं खलु अनाचमेः नाम चम् धातौ सर्वोऽपि गुणाः वर्तन्ते परन्तु अनाचमेः नाम आङ् उपसर्गपूर्वकस्य आङ् उपसर्गपूर्वकं चम् धातुं विहाय इति अर्थः सम्यक् अतः प्रकृते दीर्घः भवत्येव ष्ठिवुक्लमुचमां शिति इति दीर्घः खलु व्याख्याता कथयति आचमिकमी ममिवर्जानम् इति अस्तु अग्रे तु वार्तिकं पठ्यमानमस्ति तद् वार्तिकं तु पश्चात् पश्यामः आदौ आचामि इति प्रत्युदाहरणपक्षे रूपाणि वदामः तत्र लटि नाम चम इति धातुः अकर्मक एव खलु चमु अदने सकर्मकः चमु भक्षणे इत्यपि सकर्मकः आङ् उपसर्गपूर्वकस्यापि सकर्मकत्वमेव वा सकर्मकत्वमेव स्यात् खलु इति भाति अस्तु तर्हि प्रकृते रूपाणि वदामः तत्र लटि आचम्यते आचम्येते आचम्यन्ते आचम्यसे आचम्यते आचम्यध्वे आचम्ये आचम्यावहे आचम्यामहे एवं खलु लिटि आचमे आचमाते आचमिरे आचमिषे आचमाथे आचमिष्ठे आचमे आचमीवहे आचमीमहे
लुटि आचामिता आचामितारु आचामितारः आचामिता से आचामिता साथे आचामिता द्वे आचामिता है आचामिता स्वहे आचामिता स्महे लृटि आचामिष्यते आचामिष्यते आचामिष्यन्ते आचामिष्यसे आचामिष्यध्वे आचामिष्ये आचामिष्येथे आचामिष्यद्वे आचामिष्ये आचामिष्यावहे आचमिष्यामहे लोटि आचम्यताम् आचम्येताम् आचम्यन्ताम् आचम्यस्व आचम्येथाम् आचम्यध्वम् आचम्ये आचम्या आचम्यै आचम्यावहै आचम्यामहि लङि आचम्यता आचम्येताम् आचम्यन्त आचम्यथाः आचम्येथाम् आचम्यध्वम् आचम्ये आचम्यावहि आचम्यामहि विधिलिङि आचम्येत आचम्येयाताम् आचम्येरन् आचम्येथाः आचम्येयाथाम् आचम्येध्वम् आचम्येय आचम्येवहि आचम्येमहि लुङि आचामि क्षन्तव्य आशिलिङि आचामिषेष्ठ आचामिषीयास्ताम् आचामिषीरन् आचामिषेष्ठाः आचामिषीयास्ताम् आचामिषीढ्वम् आचामिषीय आचामिषीवहि आचामिषीमहि लृङि आचामि आचामिषाताम् आचामिषता आचामिष्ठाः आचामिषाथाम् आचामिढ्वम् आचामिषि आचामिष्वहि आचामिष्महि लृङि लुङियुक्तानि लृङि आचामिष्यता आचामिष्येताम् आचामिष्यन्त आचामिष्यथाः आचामिष्येथाम् आचामिष्यध्वम् आचामिष्यध्वम् आचामिष्य आचामिष्यावहि आचामिष्यामहि इति अत्र रूपाणि भवन्ति अग्रे वार्तिकम् अत्र अस्ति व्याख्याता कथयति अनाचमिकमी वमीनामिति मूले अस्ति खलु अनाचमिकमी वमीनामिति वक्तव्यम् इति कथयति आचमिकमी वमिवर्जानाम् इत्यर्थः नाम आचमि इत्येव न कमि इत्येतस्यापि प्रतिषेधः वक्तव्यः वमि इत्येतस्यापि प्रतिषेधः वक्तव्यः आचमि कमि वमि कमि वमि इति एतद्धातुद्वयमपि अत्र योजितं कथयति एवं कमिवम्योरपि न निषेध इति फलितं कः निषेधः दीर्घनिषेधः न एवं खलु वृद्धिनिषेधः न उदाय वृद्धिर्न स्यात् चिन् ङिति णितिकृति च इति यदुच्यमानं वर्तते नोदात्तोपदेशस्य मान्तस्य नाचमेः इत्यनेन सूत्रेण सः निषेधः अपि न इति भावः सम्यक् ततः अग्रे कथयति एवञ्च अस्तु व्याख्याता कथयति ननु कमेन णिङन्तत्वात् केवलस्य तस्य चिणादौ प्रयोगः एव नास्ति अग्रे कश्चन विशेषः उच्यमानं वर्तते किं ननु कमेर् णिङन्तत्वात् कमेर्णिङ् इति खलु उच्यते केवलस्य तस्य चिणादौ प्रयोगः एव नास्ति एवं खलु यतः कमेः णिङ् इति विधीयते खलु स्वार्थिकः पूर्वं पठितः खलु इत्यतः चिण्यायादयः इति मूले चिणि आयादयः इति णिङभावे अकामी कथयति णिङ् चिणोरप्येवम् इति ततः पूर्वम् अयं विषयः सुष्ठुतया ग्राह्यः नाम णिङ् एव भवति अतः णिङि सति पुनः चिणे अवसरः नास्ति इति न शङ्कनीयं कुतः आयादय आर्धधातुके वा आयादयः आर्धधातुके परतः विकल्पेन भवन्ति इत्युक्तमस्ति खलु पूर्वं पठितमस्ति अस्माभिः तदेव अत्र व्याख्यातो अभिप्रायः किं कथयति ननु कमेर्णिङन्तत्वात् केवलस्य तस्य चिणादौ प्रयोगः एव नास्ति इत्यतः चिणि आयादयः इति चिणि आयादयः इति णिङभावे अकामि णिङभावे च अकामि इत्यादीनि रूपाणि भवन्ति इति भावः परन्तु अत्र अस्माभिः आदौ कमु इति धातोः आरम्भात् रूपाणि वक्तव्यानि भविष्यन्ति ततः परं चिणि आयादयः इति णिङभावे इति अस्याः पङ्क्तेः समन्वयनमत्र करिष्यते यतः अयं विशेषेण तत्र लुङं पुरस्कृत्य कथयन्नस्ति ग्रन्थकारः सम्यक् मङ्गलं कुर्मः श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरदिवं तोष्टुयमानोऽप्यौणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च
कर्मतिङ्प्रकरणे प्रकरणस्य भावकर्मतिङ्प्रकरणस्य अस्य षष्ठ एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।